अभिवादये। अहमस्मि शङ्कररूजः, काल्नामहाविद्यालयस्य शिक्षकशिक्षणविभागस्य एकः छात्रः। अत्र भवतां स्वागतम् एतस्मिन् अन्तर्जालीयकक्षायाम्। अधुना अहम् ई-काण्टेण्ट् माध्यमेन अष्टमश्रेण्याः संस्कृतविषयस्य प्रभातकालः इति प्रथम अध्यायस्य अध्ययनं कुर्मः। रजनी प्रभाता, स्मरणीयं प्रातः। अपगता तमोमयी निशा, अर्थात दूरीभूता अंधकाराच्छन्न निशा। पूर्वगगने उदेति रक्तिमः तपनः, पूर्वदिशायां रक्तिमः सूर्यः उदेति। भान्ति लोहिताः किरणाः। मन्दं मन्दं च प्रवहति शीतलः समीरणः, शीतलः वायुः मन्दं मन्दं प्रवहति। अपि च वृक्षशाखासु कूजन्ति विहगाः। ये विहगाः सन्ति ते वृक्षशाखासु कूजनं कुर्वन्ति। निद्रां त्यजन्ति सकलाः जीवाः। विकसन्ति कानने कुसुमानि, कुसुमानि नाम पुष्पाणि कानने उद्याने विकसन्ति। सरोवरे जलाशये कमलानि प्रस्फुटन्ति, एवं च सौरभं वितरन्ति। मधुरं गुञ्जन्ति मधुकराः, मधुकराः अर्थात भ्रमराः किं कुर्वन्ति? ते मधुरं गुञ्जन्ति। शिशवः हस्तमुखं प्रक्षालयन्ति। भक्ताः ईश्वरसेवां कुर्वन्ति। भगवतः उपासकाः ईश्वरसेवां कुर्वन्ति। गोपालाः गाः गोचारणक्षेत्रं नयन्ति। मृगशावकाः सानन्दं नृत्यन्ति। मृगशावकाः आनन्देन सहितं नृत्यन्ति। क्षेत्रं गच्छन्ति कृषकाः, कृषकाः स्वकार्यसम्पादनार्थं क्षेत्रं प्रति गच्छन्ति। अयमेव अध्ययनस्य कालः, यतो हि अस्मिन् समये एव अध्ययनस्य उपयुक्तकालः। अतः तापसाः अर्थात तपस्विनः वेदान् पठन्ति। छात्राः पठन्ति पुस्तकानि। ब्राह्मणाः पूजयन्ति देवान्। सर्वे स्वस्वकार्येषु प्रवृत्ताः भवन्ति। सर्वे जनाः, सर्वे मनुष्याः स्वस्वकार्येषु प्रवृत्तरताः सन्ति। धन्यवादः। अभिनवपाठेन सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।